श्री गणेशाय नमः। अथ द्वितीयोऽध्यायः। हरिः ॐ महासहस्रशीर्षपुरुषः सहस्राक्षः सहस्रपादः सभोमिगन्धर्वचतुर्थपादधिष्ठद्धसाङ्गुलम् पुरुष एवेदकम् सर्वम् जलभूतम् जलच्च भाव्यम् ेनाधिरोहति एतावास्य महिमादो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वौ दैतोरुखः मत्सासनानदने अवेत्ततोऽभिराडजायदभिराजो अधिपुरुषः स जातो अत्यरिच्यतपश्चाद्भूमिमतो पुरः चतुमाण्या गर्भहुतः संवृतम् मृगराज्यम् मापतो चक्रे वायव्यानारण्य ग्राम्याश्च चेतसमान्या सर्वोदरिचः सामानि जगनेरेठन्दागंसे जगनेरेत्पदमाद्यजुष्पदमाद्यजायत तदमाद्यवा अजायन्दजे केशो भयादतः गावो ञ्जातमग्रतः तेन देवायजन्तसाध्याधिकयश्च जे जत्पुरुखम् व्यदधो गतिधाव्यकल्पयन्न मोकम् किमस्यातेत्यम् बाहो किमोरोपादाच्येते ब्राह्मणो कृतः पुरोदर्यायवैश्यः परभ्राङ्गुन्दोद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोताद्वाईश्वराणमुखाग्निरजायत नाभ्या आसेदन्तरिक्षगं शेर्णो द्योः समवर्तता परिभ्याम्भो मद्दिशः श्रोत्रान् तथा लोकान् अकल्पयन्न यत्तो लोकेण विका देव यज्ञमदन्वद वसन्तोऽस्यासीदार्जङ्ग्रीकमहिरमः शरद्धवेः सत्तास्या सन्फरिदयस्त्रीः सप्तसमिदा क्रेताः देवाजज्ञन्तन्नवान पावनन् पुरुखम् वसोम यज्ञमय छन्ददेवास्तानि धर्माणि प्रथमान्यासन्न एहनादम् महिमानः स छन्दयुतरपूर्वे साध्याः छन्दि देवाः अर्व्याः संमृताः ऋणिव्यैरसाश्च विद्वकर्मणः समवर्ताग्रे तस्य दृष्टाभिरलोपमेति तन्मर्तस्य देवत्वा माया नामगरे वेदाहमेतम् पुरुतम् महान्तमादित्यवर्णन्तमतः अर्तातमेव विभुवादिमृत्युमेति नान्यः
गर्भे अंतर जायमान बहुधा विजायते तस्यागनेम परिपश्यन्ति धीरास्तस्मिन् हतस्तर्भवानानि वृता यो देवेभ्यः आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मन्धनयन्तो देवा अग्रे साधपुरोवान्न जस्त्वैवं ब्राह्मणो विद्यादस्य देव तदन्वसे श्रेष्ठते लक्ष्मीश्चापज्ञा भोराग्रे पार्श्वे नक्षत्राणिरोपमसनेन व्यात्तं माहिषणन्निखाणामुम् इखाणा सर्वलोकम् इखाणा हरिः ॐ।